दशरथकृतशनिस्तोत्रम् दशरथ उवाच श्रीगणेशाय नमः श्रीसरस्वतेय नमः ॐ शं शने नमः कृष्णाय नीलाय कीतिकण्ठनिभाय च नमः कालाग्निरूपाय वृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरं भयाकृते नमा पुष्कलगात्राय स्कूलरोणेथ वै नमः नमो दीर्घाय शुष्काय कालद्रंष्टनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे च अधो नमस्तेस्तु नमस्ते नमोस्तुते। ते नमो मंदगते तुभ्यं निस्त्रिंशाय नमोस्तुते। ते तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षु नमस्तेस्तु स्तु ुष्टो ददासि वैराज्यं दुष्टो ह शीततत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलताः प्रसाद कुरु मे सौरे वारदो भवभास्करे एवं स्तुतस्तदा सौरे ग्रहराजो महाबलाः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् हायामार्तण्डसम्भूतम् नमामी शनेश्वर ओ शनेशराय नम आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सब्सक्राइब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद